श्रीगुरुभ्यो नमः। हरिः ओम्। अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षम् स बाह्याभ्यन्तरः शुचिः। पुण्डरीकाक्ष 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 आचम्य केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, सङ्कर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अथोक्षराय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमो नमः। भूतोच्छाटनम् उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषामविरोधेन ब्रह्मकर्म समारभे। प्राणायामः ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओमापोज्योतिन सोऽमृतम् ब्रह्म भूर्भुवस्सु भरोम्। सङ्कल्पः मम उपात्ता समस्तदुरितक्षयद्वारा श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थम् शुभाभ्याम् शुभे शोभने अभ्युदयमुहूर्ते श्रीमहाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे कृष्णागोदावर्योर्मध्यप्रदेशे शोभनगृहे समस्तदेवता ब्राह्मण हरिहर गुरुचरणसन्निधौ अस्मिन् वर्तमान यावहारिकचान्द्रमानेन शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुण विशेषण विशिष्टायाम् शुभतिथौ श्रीमान् गोत्रः शर्मा अहम् प्रातः सन्ध्याम् उपासिषे मार्जनम् आपोहिष्ठामयो भुवः तान ऊर्जे दधातन महेरणाय चक्षते यो वशिवतमो रथः तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवः यस्य क्षयाय जिन्वथ आपो जनयथा जनः मन्त्रजलप्राशनम् सूर्यश्च मामन्युश्च मन्युपदयश्च मन्युकृतेभ्यः पापेभ्यो रक्षन्ताम् यद्रात्र्या पापमकारुषम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण शिष्ण्या रात्रिस्तदवलुम्पतु यत्किञ्चदुरिदम् मयि इदमहम् माममृतयोनौ सूर्ये ज्योतिषि जुहोमि स्वाहा मार्जनम् दधिग्रावण्णो अकारिषम् जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्रणः योगुंसितारिषत् आपोहिष्ठामयो भुवः तान ऊर्जे दधातन महेरणाय चक्षते यो वशिवतमो रथः तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवः यस्य क्षयाय जिन्वथ आपो जनयथा जनः हिरण्यवर्णाश्रुतयः पावकाः जातु जातः कस्य भूयास्मिन्द्रः अग्निया गर्भन्दधिरे विरूपास्तान आपश्यग्रस्यो नाम बन्धु यातागुम् राजा वरुणो याति मध्ये दत्यानुरे अपपश्यञ्जनानाम् मधुस्तुतश्रुतयो या पावकाः तान आपश्यग्रस्यो नाम बन्धु यातान् देवादिविशृण्वन्ति पक्षय्या अन्तरिक्षे बहुधा भवन्ति या पृथिवीम् पयसोन्दन्ति शुक्रास्तान आपश्यग्रस्यो नाम बन्धु शिवेन मा चक्षुषा पश्यताप शिवया अनुवोपस्पृश तत्त्वजम् मे सर्वागुम् अग्नेगुम् रक्षुषतो भुवे भौमहिवच्चोपलमोजो निधत्त द्रुपदादिवमुञ्चतु द्रुपदादिवेन्वमुचानः
सिन्नस्नात्वेमलादिव भूतम् पवित्रेणेवाद्यम् आवशृन्धन्तु मैनतः आचम्या अर्घ्यप्रदानम् पूर्वोक्त एवम् गुण विशेषण विशिष्टायाम् शुभतिथौ प्रातः सन्ध्या अर्घ्यप्रदानम् करिष्ये ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् प्रदक्षिणम् उद्यन्तमस्तयन्तमादित्यमभिध्यायन् कुर्वन् ब्राह्मणो विद्वान् सकलम् भद्रमश्नुते अथवादित्यो ब्रह्मेति ब्रह्मैव तन् ब्रह्माप्येति य एवम् वेद अथवादित्यो ब्रह्मा सन्ध्याङ्गदर्पणम् आगम्य मम उपात्ता समस्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् प्रातः सन्ध्याङ्गदर्पणम् करिष्ये सन्ध्याम् दर्पयामि गायत्रीम् दर्पयामि ब्राह्मीम् दर्पयामि निमृतीम् दर्पयामि गायत्री आवाहनम् ओमित्येकाक्षरम् ब्रह्म अग्निर्देवता ब्रह्म इत्यारुषम् गायत्रम् छन्दम् परमात्मम् स्वरूपम् सायुज्यम् विनियोगम् आयातु वरदा देवी अक्षरम् ब्रह्म संहितम् गायत्रीम् छन्दताम् आदेरम् ब्रह्म जुषस्व मे यदह्नात् कुरुते पापम् तदह्नात् प्रतिमुच्यते यद्रात्र्यात् कुरुते पापम् तद्रात्र्यात् प्रतिमुच्यते सर्ववर्णे महादेवि सन्ध्या विद्ये सरस्वती ओजोऽसि सहोऽसि बलमसि प्राजोऽसि देवानाम् भामनामासि विश्वमसि विश्वायुः सर्वमसि सर्वायुरभिभूरो गायत्रीमावाहयामि सावित्रीमावाहयामि सरस्वतीमावाहयामि छन्दर्षीणावाहयामि श्रियमावाहयामि गायत्र्या गायत्री छन्दो विश्वामित्वरुषः सविता देवताग्निर्मुखम् ब्रह्मा शिरो विष्णुर्हृदयकम् रुद्रशिखा पृथिवी योनिः प्राणापानव्यानोदानसमाना सुप्राणा श्वेतवर्णा साङ्ख्यायनतगोत्रा गायत्री चतुर्विंशत्यक्षरा त्रिपदा चक्षुक्षिः पञ्चशीर्षोपनयने विनियोगः ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमाभो ज्योतिरसो मृतम् ब्रह्म भूर्भुवस्सु परोम् आगम्य गायत्री जपसङ्कल्पः मम उपात्ता समस्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् प्रातः सन्ध्याङ्गगायत्री महामन्त्रजपम् करिष्ये करन्यासः ॐ तत्सवितुः ब्रह्मात्मने अङ्गुष्ठाभ्याम् नमः वरेण्यम् विष्णवात्मने तर्जनीभ्याम् नमः भर्गो देवस्य रुद्रात्मने मध्यमाभ्याम् नमः धीमहि सत्यात्मने अनामिकाभ्याम् नमः धियो यो नः ज्ञानात्मने कनिष्ठिकाभ्याम् नमः प्रचोदयात् सर्वात्मने करतलकरपृष्ठाभ्याम् नमः अङ्गन्यासः ॐ तत्सवितुः ब्रह्मात्मने हृदयाय नमः वरेण्यम् विष्णवात्मने शिरसे स्वाहा भर्गो देवस्य रुद्रात्मने शिखायै वषट् धीमहि सत्यात्मने कवचाय हुम् धियो यो नः ज्ञानात्मने नेत्रत्रयाय भूषट् प्रचोदयात् सर्वात्मने अस्त्राय फट् भूर्भुवस्सु वरोमिति दिग्बन्धः ध्यानम् मुक्ताविद्रुमहे मनीलधवलच्छायैर्मुखे तीक्ष्णैः युक्तामिन्दुनिबद्धरत्नमकुटाम् तत्त्वार्थवर्णात्मिकाम् गायत्रीम् वरदामयाङ्कुशकशा शुभ्रम् कपालम् गदाम् शङ्खम् चक्रमथारविन्दयुगलम् हस्तैर्वहन्तीम् भजे मुद्रा प्रदर्शनम् सुमुखम् सम्पुटम् चैव विततम् विस्तृतम् तथा द्विमुखम् त्रिमुखम् चैव चतुः पञ्चमुखम् तथा षण्मुखोऽथो मुखम् चैव व्यापकाञ्जलिकम् तथा शकटम् यमपाशम् च ग्रथितम् सम्मुखोन्मुखम् प्रलम्बम् मुष्टिकम् चैव मत्स्यः कूर्मो वराहकम् सिंहाक्रान्तम् महाक्रान्तम् मुद्गरम् पल्लवम् तथा 24 मुद्रा वै
गायत्र्या सुप्रतिष्ठिताः यो देवः सवितास्माकम् धियो धर्मादिगोचराः प्रेरयेत्तस्य यद्भर्गस्तद्वरेण्यमुपास्महे गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। अथ गायत्री महामन्त्रजपः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। तत्सद्ब्रह्मार्पणमस्तु। जपावसानम् आचम्या मम उपात्ता समस्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् प्रातः सन्ध्याङ्गगायत्री महामन्त्रजपावसानम् करिष्ये। करन्यासः ॐ तत्सवितुः ब्रह्मात्मने अङ्गुष्ठाभ्याम् नमः। वरेण्यम् विष्णवात्मने तर्जनीभ्याम् नमः। भर्गो देवस्य रुद्रात्मने मध्यमाभ्याम् नमः। धीमहि सत्यात्मने अनामिकाभ्याम् नमः। धियो यो नः ज्ञानात्मने कनिष्ठिकाभ्याम् नमः।
प्रचोदयात् सर्वात्मने करतलकरपुष्ठाभ्याम् नमः अङ्गन्यासः ॐ तत्सवितुः ब्रह्मात्मने हृदयाय नमः वरेण्यम् विष्णवात्मने शिरसे स्वाहा भर्गो देवस्य रुद्रात्मने शिखायै वषट् धीमहि सत्यात्मने कवचाय हुम् धियो यो नः ज्ञानात्मने नेत्रत्रयाय भूषट् प्रचोदयात् सर्वात्मने अस्ताय फट् भूर्भुवस्सुवरोमिति दिग्विमोकः ध्यानम् मुक्ता विद्रुमहे मनेलधवलच्छाये मुखे तीक्ष्णैः युक्तामिन्दुनिबद्धरत्नमकुटाम् तत्त्वार्थवर्णात्मिकाम् गायत्रीम् वरदाभयाम् कुशकशा शुभ्रम् कपालङ्गदाम् शङ्खम् चक्रमतारविन्दयुगलम् हस्तैर्वहन्तीम् भजे सुरभिज्ञानचक्रे च योनिः कूर्मोदपङ्कजम् लिङ्गम् निर्याणमुद्रा च अष्टमुद्रा प्रकीर्तिताः यो देवः सवितास्माकम् धियो धर्मादिगोचराः प्रेरयेत्तस्य यद्भर्गस्तत्वरेण्यमुपास्महे गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः तत्सद्ब्रह्मार्पणमस्तु प्रातः सूर्योपस्थानम् मित्रस्य दर्शनेशो देवस्य तारतिम् सत्यम् चित्रस्य वस्तमम् मित्रोचरानुजातयति प्रचारम् मित्रोदाधारपृथिवीमुदद्याम् मित्रकृष्टेन निमिषाभितस्ते सत्याय हव्यम् कृतवद्विधेम प्रतमित्रमत्तो अस्तु प्रयस्वान्यस्त आदित्यतिक्षति व्रतेन न हन्यते न जीयते त्वोतो नैनमगुंहो अश्नोत्यन्तितो न दूरात् दिक्नमस्कारः नमः प्राच्यै दिशे यास्य देवता एतस्याम् प्रतिवदन्ति एताभ्यश्च नमो नमः दक्षिणायै दिशे यास्य देवता एतस्याम् प्रतिवदन्ति एताभ्यश्च नमो नमः तदीच्यै दिशे यास्य देवता एतस्याम् प्रतिवदन्ति एताभ्यश्च नमो नमः उदीच्यै दिशे यास्य देवता एतस्याम् प्रतिवदन्ति एताभ्यश्च नमो नमः ऊर्ध्वायै दिशे यास्य देवता एतस्याम् प्रतिवदन्ति एताभ्यश्च नमो नमः अधरायै दिशे यास्य देवता एतस्याम् प्रतिवदन्ति एताभ्यश्च नमो नमः अवान्तरायै दिशे यास्य देवता एतस्याम् प्रतिवदन्ति एताभ्यश्च नमो नमः मुनिनमस्कारः नमो गङ्गाय मुनयोर्मध्ये वसन्ति ते मे प्रसन्नात्मानश्चिरञ्जीविनम् वर्धयन्ति नमो गङ्गाय मुनयोर्मुनिभ्यश्च नमो नमो गङ्गाय मुनयोर्मुनिभ्यश्च नमः देवता नमस्कारः सन्ध्यायै नमः सावित्र्यै नमः गायत्र्यै नमः सरस्वत्यै नमः सर्वाभ्यो देवताभ्यो नमः देवेभ्यो नमः ऋषिभ्यो नमः मुनिभ्यो नमः गुरुभ्यो नमः पितृभ्यो नमः कामोकारुषीन् नमो नमः मञ्जुलकारुषीन् नमो नमः पृथिव्यापत्तेजो वायुराकाशात् ॐ नमो भगवते वासुदेवाय यारुम् सदा सर्वभूतानि चराणि स्थापराणि च सायम् प्रातर्नमस्यन्ति समातञ्च अभिरक्षतु शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयम् विष्णुर्विष्णोश्च हृदयम् शिवः यथा शिवमयो विष्णुरेवम् विष्णुमयः शिवः यथान्तरम् न पश्यामि तथा मे स्वस्तिरायुषी नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः उत्तमे शिखरे जाते भूम्याम् पर्वतमूर्धनि ब्राह्मणेभ्योऽभ्यनुज्ञाता गच्छते यथा सुखम् स्तुतो मया वरदा वेदमाता प्रचोदयन्ती पवने द्विजाता आयुपृथिव्याम् द्रविणम् ब्रह्मवर्चतम् मह्यम् दत्त्वा प्रजातम् ब्रह्मलोकम् नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः चिरञ्जावा पृथिवी सत्यमस्तु पितर्मादर्यधिहोपब्रुवेवाम् भूतम् देवानामवमे अवोभिः विद्याभेदम् रुचिरम् जीवदानम् आकाशात् परितन्तोऽयम् यथा गच्छति सागरम् सर्वदेव नमस्कारः केशवम् प्रतिगच्छति सर्ववेदेषु यत्पुण्यम् सर्वतीर्थेषु यत्फलम् तत्फलम् पुरुषमाप्नोति स्तुत्वा देवम् जनार्दनम् वासनात् वासुदेवस्य वासितन्ते जगद्वयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु शर्मा अहम्भो अभिवादये आचम्या कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम् परस्मै श्रीमन्नारायणायेति समर्पयामि सर्वम् श्रीपरमेश्वरार्पणमस्तु।